श्रीरामाद्यवतारः निर्वृत्ते तु क्रतौ तस्मिन्हयमेधे महात्मनः प्रतिगृह्य सुरा भागान् प्रतिजग्मुर्यथागतम् समाप्तदीक्षानियमः पत्नीगणसमन्वितः प्रविवेश पुरीं राजा सबृत्य बलवाहनः यथार्हं पूजितास्तेन राज्ञा वै पृथिवीश्वराः मुदिताः प्रययुर्देशान् प्रणम्य मुनिपुङ्गवम् श्रीमतां गच्छतां तेषां स्वपुराणि पुरात्ततः बलानि राज्ञां शुभ्राणि प्रहृष्टानि चकासिरे गतेषु पृथिवीसेषु राजा दशरथस्तदा प्रविवेश पुरीं श्रीमान् पुरस्कृत्य द्विजोत्तमान् शान्तया प्रययौ सार्धमृष्यशृङ्गः सुपूजितः अन्वीयमानो राज्ञात सानुयात्रेण धीमता एवं विसृज्य तान् सर्वान् राजा सम्पूर्णमानसः उवास सुखितस्तत्र पुत्रोत्पत्तिं विचिन्तयन् ततो यज्ञे समाप्ते तु ऋतूनां षट्समत्ययुः ततश्च द्वादशे मासे चैत्रे नावमिके तिथौ नक्षत्रेदितिदैवत्ये स्वोच्चसंस्थेषु पञ्चसु ग्रहेषु कर्कटे लग्ने वाक्पताविन्दुना सह प्रोद्यमाने जगन्नाथं सर्वलोकनमस्कृतं कौसल्याजनयद्रामं दिव्यलक्षणसंयुतं विष्णुवर्धं महाभागं पुत्रमैक्ष्वाकुवर्धनं कौसल्या सुसुभे तेन पुत्रेणामित तेजसा यदा वरेण देवानामदितिर्वज्रपाणिना भरतो नाम कैकेय्यां जज्ञे सत्यपराक्रमः साक्षाद्विष्णोश्चतुर्धभागः सर्वैः समुदितो गुणिः अध लक्ष्मणशत्रुघ्नौ सुमित्राजनयत्सुतौ सर्वास्त्रकुशलौ वीरौ विष्णुवर्धसमन्वितौ पुष्ये जातस्तु भरतो मीनलग्ने प्रसन्नदीः सार्पे जातौ च सौमित्री कुलीरेऽभ्युदिते रवौ राज्ञः पुत्रा महात्मानश्चत्वारो जज्ञिरे पृथक् गुणवन्तोऽनुरूपाश्च रुच्या प्रोष्ठपदोपमाः जगुः कलं च गन्धर्वाननृतुश्चाप्सरोगणाः देवदुन्दुभयो नेदुः पुष्पवृष्टिश्च काच्युता उत्सवश्च महानासीदयोध्यायां जनाकुलः रथ्याश्च जनसम्बाधा नटनर्तकसङ्कुलाः गायनैश्च विराविण्यो वादकैश्च तथा परैः प्रदेयांश्च ददौ राजा सूतमागधवन्दिनां ब्राह्मणेभ्यो ददौ वित्तं गोधनानि सहस्रशः अतीत्यैकादशाहं तु नामकर्म तथा करोत् ज्येष्ठं रामं महात्मानं भरतं कैकेयीसुतं सौमित्रिं लक्ष्मणमिति शत्रुघ्नमपरं तथा वसिष्ठः परमप्रीतो नामानि कृतवांस्तदा ब्राह्मणान् भोजयामास पौरजानपदानपि अद्ब्राह्मणानां च रत्न उगममितं बहु तेषां जन्मक्रियादीनि सर्वकर्माण्यकारयत् तेषां केतुरिव ज्येष्ठो रामो रतिकरः पितुः बभूव भूयो भूतानां स्वयंभूरिव सम्मतः सर्वे वेदविदः शूराः सर्वे लोकहिते रताः सर्वे ज्ञानोपसम्पन्नाः सर्वे समुदिता गुणिः तेषामपि महातेजा रामः सत्यपराक्रमः इष्टः सर्वस्य लोकस्य शशाङ्क इव निर्मलः गजस्कन्धे स्वपृष्ठे च रथचर्यासु सम्मतः धनुर्वेदे च निरतः पितृशुश्रूषणे रतः बाल्यात् प्रभृति सुस्निग्धो लक्ष्मणो लक्ष्मीवर्धनः रामस्य लोकरामस्य भ्रातुर्ज्येष्ठस्य नित्यशः सर्वप्रियकरस्तस्य रामस्यापि शरीरतः लक्ष्मणो लक्ष्मीसम्पन्नो बहिः प्राण इवापरः न च तेन विना निद्रां लते पुरुषोत्तमः मृष्टमन्नमुपानीतमश्नाति न हि तं विना यदा हि हयमारूढो मृगयां याति राघवः तदैनं पृष्ठतोऽभ्येति सदनुः परिपालयन् भरतस्यापि शत्रुघ्नो लक्ष्मणावरजो हि सः प्राणिः प्रियतरो नित्यं तस्य चासीत् तदा प्रियः स चतुर्भिर्महाभागैः पुत्रैर्दशरथः प्रियैः बभूव परमप्रीतो वेदैरिव पितामहः ते यदा ज्ञानसम्पन्नाः सर्वे समुदिता गुणिः ह्रीमन्तः कीर्तिमन्तश्च सर्वज्ञा दीर्घदर्शिनः तेषामेवं प्रभावानां सर्वेषां दीप्ततेजसां पिता दशरथो हृष्टो ब्रह्मा लोकाधिपो यथा ते चापि मनुजव्याघ्रा वैदिकाध्ययने रताः पितृशुश्रूषणरता धनुर्वेदे च निष्ठिताः अध राजा दशरथस्तेषां दारक्रियां प्रति चिन्तयामास धर्मात्मा सोपाध्याय सबान्धवः तस्य चिन्तयमानस्य मन्त्रिमध्ये महात्मनः अभ्यागच्छन् महातेजा विश्वामित्रो महामुनिः स राज्ञो दर्शनाकाङ्क्षी द्वाराध्यक्षानुवाचः शीघ्रमाख्यातं मां प्राप्तं कौशिकं गादिनः सुतं तच्छ्रुत्वा वचनं त्रासाद्राज्ञो वेश्म प्रदुद्रुवुः सम्भ्रान्तमनसः सर्वे तेन वाक्येन चोदिताः ते गत्वा राजभवनं विश्वामित्रं ऋषिं तदा प्राप्तमावेदयामासुर्नृपायैक्ष्वाकवे तदा तेषां तद्वचनं श्रुत्वा सपुरोधा समाहितः प्रत्युज्जगाम तं हृष्टो ब्रह्माणमिव वासवः तं दृष्ट्वा ज्वलितं दीप्त्या तापसं संसितव्रतं प्रहृष्टवदनो राजा ततोर्घ्यं समुपाहरत् स राज्ञः प्रतिगृह्यार्घ्यं शास्त्रदृष्टेन कर्मणा कुशलं चाव्ययं चैव पर्यपृच्छन्नराधिपं पुरे कोसे जनपदे बान्धवेषु सुहृत्सु च कुशलं कौशिको राज्ञः पर्यपृच्छत्सु धार्मिकः अपि ते सन्नताः सर्वे सामन्ता रिपवो जिताः दैवं च मानुषं चापि कर्म ते साध्वनुष्ठितं वसिष्ठं च समागम्य कुशलं मुनिपुङ्गवः ऋषींश्चान्यान्यथा न्यायं महाभागानुवाचः ते सर्वे हृष्टमनसस्तस्य राज्ञो निवेशनं विविशुः पूजितास्तत्र निषेधुश्च यथार्हतः
अध हृष्टमना राजा विश्वामित्रं महामुनिम् उवाच परमोदारो हृष्टस्तमभिपूजयन् यथामृतस्य सम्प्राप्तिर्यथा वर्षमनूदके यथा सदृशदारेषु पुत्रजन्मा प्रजस्य वै प्रणष्टस्य यथा लाभो यथा हर्षो महोदये तदैवागमनं मन्ये स्वागतं ते महामुने कं च ते परमं कामं करोमि किमु हर्षितः पात्रभूतोऽसि मे ब्रह्मन्दिष्ट्या प्राप्तोऽसि धार्मिका अद्य मे सफलं जन्म जीवितं च सुजीवितम् पूर्वं राजर्षिशब्देन तपसा द्योतितप्रभः ब्रह्मर्षित्वमनुप्राप्तः पूज्योऽसि बहुधा मया तदद्भुतमिदं ब्रह्मन् पवित्रं परमं मम शुभक्षेत्रगतश्चाहं तव सन्दर्शनात् प्रभो ब्रूहि यत्प्रार्थितं तुभ्यं कार्यमागमनं प्रति इच्छाम्यनुगृहीतोऽहं त्वदर्थपरिवृद्धये कार्यस्य न विमर्शं च गन्तुमर्हसि कौशिका कर्ता चाहमशेषेण दैवतं हि भवान् मम चायमनुप्राप्तो महानभ्युदयो द्विजा तवागमनजः कृत्स्नो धर्मश्चानुत्तमो मम इति हृदयसुखं निशम्य वाक्यं श्रुतिसुखमात्मवता विनीतमुक्तं प्रदितगुणयसा गुणैर्विशिष्टः परमऋषिः परमं जगाम हर्षम् इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 18 सर्गः। पाइप